भविष्यपुराणम् उत्तरपर्व चतुरधिकद्विशततमोऽध्यायः। शर्कराचलदानविधिवर्णनम्। श्रीकृष्ण उवाच अथ सम्प्रवक्ष्यामि शर्कराचलमुत्तमम् यस्य प्रदानात् विष्ण्वर्क रुद्रास्तुष्यन्ति सर्वदा। अष्टभिः शर्कराभारैरुत्तम स्यान् महाचलः चतुर्भिर्मध्यमप्रोक्तो भाराभ्यामधमस्मृतः। भारेणैवार्धभारेण कुर्याद्यश्चाल्पवित्तवान् विष्कम्भपर्वतान् कुर्यात् तुरीयांशेन मानवः। धान्यपर्वतवत्सर्वम् आसाद्य रससंयुतम् मेरोरुपरि तस्तद्वस्थाप्य हेमतरुस्त्रयम्। मन्दारपारिजातश्च तृतीयकल्पपादपः एतद्वृक्षत्रयं मूर्ध्नि सर्वेष्वपि निधापयेत्। हरिचन्दनसन्तानौ पूर्वपश्चिमभागयोः निवेश्यो सर्वशैलेषु विशेषाच्चर्कराचले। मन्दरे कामदेवं तु कन्दभस्य तले न्यसेत्। जम्बोवृक्षतले कार्यो गरुण्मान् गन्धमादने। प्राङ्मुखो हेममूर्तिश्च हंस स्याद्विपुलाचले। हैमी श्रेयोर्थिभिः कार्या सुरभिर्दक्षिणामुखी। धान्यपर्वतवत्सर्वम् आवाहनमखादिकम् कृत्वाथ गुरवे दद्यान् मध्यमं पर्वतोत्तमम्। ऋत्विग्भ्यश्चतुरशैलान् इमां मन्त्रानुदीरयेत्। सौभाग्यामृतसारोऽयं परमशर्करायुतः। यस्मादानन्दकारी त्वं भव शैलेन्द्र सर्वदा। अमृतं पिबतां येतो निष्पेतुर्भुवि शीकराः। देवानां तत्समुत्थोऽसि पाहि न शर्कराचल। मनो भव धनुर्मध्यात् उद्भूता शर्करायतः। तन्मयोऽसि महाशैल पाहि संसारसागरात्। यो दद्याच्चर्कराशैलम् अनेन विधिना नरः सर्वपापविनिर्मुक्तः स याति शिवमन्दिरम्। चन्द्रादिसार्चिसङ्काशम् अधिरुह्यानो जीविभिः। सहैव यानमातिष्ठेत् सतो विष्णोपदे दिवि। ततः कल्पशतान्ते तु सप्तद्वीपाधिपो भवेत्। आयुरारोग्यसम्पन्नो यावज्जन्मायुतत्रयम्। भोजनं शक्तितो दद्यात् सर्वशैलेष्वमत्सरः। स्वयं वाक्षारलवणम् अश्नीयात् तदनुज्ञया। पर्वतोपस्करं सर्वं प्रापयेत् ब्राह्मणालयम्। आसीत् पुरा ब्रह्मकल्पे धर्ममूर्तिर्नराधिपः। सुहृच्चक्रस्य निहता येन दैत्या सहस्रशः। सोमसूर्यादयो यस्य तेजसा विगतप्रभाः। भवन्ति शतशो येन राजानोऽपि पराजिताः। यथेच्छारोपधारी च मनुष्योऽप्यपवारितः।
तस्य भानुमती नाम भार्या त्रैलोक्यसुन्दरी लक्ष्मीरिव च रूपेण निर्जितामरसुन्दरी राज्ञस्तस्याग्रमहिषीं प्राणेभ्योऽपि गरीयसी दशनारीसहस्राणां मध्ये श्रीरिव राजते नृपकोटे सहस्रेण न कदाचित् प्रमुच्यते स कदाचित् स्थानगतं पप्रच्छ स्वं पुरोहितम् विस्मयाविष्टहृदयो वसिष्ठमृषे सत्तमम् भगवन् केन धर्मेण मम लक्ष्मीरनुत्तमा कस्माच्च विपुलं तेजो मच्चरीरे सदुत्तमम् वसिष्ठवाच पुरा लीलावती नाम वेश्या शिवपरायणा तया दत्तश्चतुर्दश्यां गुरवे लवणाचलः हेमवृक्षामरैः सार्धं यथावद्विधिपूर्वकः शूद्रसुवर्णकारस्तो नाम्ना शौण्डोऽभवत्तदा भृत्यो लीलावती गेहे तेन हैमा विनिर्मिताः तरवोमरमुख्याश्च श्रद्धायुक्तेन पार्थिव अतिरूपेण सम्पन्नान् घटयित्वा ततो हृदि धर्मकार्यमतिं ज्ञात्वा नागृहीत कथञ्चन उज्ज्वलितास्तु तत्पत्न्या सुवर्णामरपादपाः लीलावती गृहे पार्श्वे परिचर्या च पार्थिव कृतं ताभ्यां प्रहर्षेण द्विजशुश्रूषणादिकं सा तु लीलावती वेश्या कालेन महता नृप सर्वपाप विनिर्मुक्ता जगाम शिवमन्दिरं योऽसौ सुवर्णकारश्च दरिद्रोऽप्यति सत्त्ववान् न मूल्यमादात् वेश्यातः स भवानिह साम्प्रतं सप्तद्वीपपतिर्जातः सूर्यायुतसमप्रभः यया सुवर्णरचितास्तरवो हेमदेवताः सम्यक् उज्ज्वलिता पत्नी सेयं भानुमती तव उज्ज्वालनादुज्ज्वलरूपमस्याः सुजातमस्मिन् भुवनाधिपत्यं तस्मात् कृतं तत्परिकर्मरात्रा अनुद्धताभ्यां लवणाचलस्य तस्माच्च लोकेष्वपराजितस्त्वम् आरोग्यसौभाग्ययुता च लक्ष्मीः तस्मात् त्वमप्यत्र विधानपूर्वं धान्याचलादीन् दशधा कुरुष्व तथेति सम्पूज्य च धर्ममूर्ते वचो वसिष्ठस्य ददोस सर्वान् धान्याचलादीन् क्रमशः पुरारेर्लोकं जगामामरपूज्यमानः यश्चाधनः पश्यते दीयमानं मेरो प्रदानम् इह धर्मपरो मनुष्यः शृणोति भक्त्या परया प्रमादी विकल्मषसोऽपि दिवं प्रयाति दुःस्वप्नं प्रशभम् उपैति
नाट्यमाणे शैलेन्द्रभवभयभेदेन नराणाम् यः कुर्यात् किमुनृपः पुङ्गवेहः सम्यक् शान्तात्मा हरिहरः पुरमेति जन्तुः शान्तात्मा हरिहरपुरमेति जन्तुः इति श्रीभविष्यमहापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे शर्कराचलदानविधिवर्णनं नाम 4अधिक 200तमोऽध्यायः।